జగద్గురు శంకరాచార్య మహారాజ్ కి జై బోలో జగద్గురు ఆది శంకరాచార్య మహారాజ కి జై బోలో జగద్గురు శ్రీ ఎడతూరి యోగానంద పీఠ శివానంద భారతి స్వామీజీకి జై బోలో జగద్గురు శంకరాచార్య శ్రీ పుష్పగిరి పీఠాధీశ్వర శ్రీ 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 విద్యాశంకర భారతి స్వామీజీకి గట్టిగా జై జై శరదే బాహిమాం శంకర రక్షమాం శంకర రక్షమాం శంకర రక్షమాం శారదే బాహిమాం శంకర రక్షమాం మైక్లు అన్నీ కరెక్ట్ గా ఉన్నట్టేనా జగద్గురువులు మనందరినీ ఆశీర్వదించారు కాబట్టి మనం చక్కగా సౌందర్య లహరిని ఆరంభం చేసుకుందాం సర్వమంగళదాయినే కర్త సర్వమంగళ దాయి శంకరాచార్యవర్యాయ शिवः युक्तो यदि भवति शक्तः प्रभवितुम् न चेदेवम् देवो न खलु शतस्पन्दितुमपि अत स्वाराध्या हरिहरविलञ्चादिभिरपि हर प्रणन्तुम् स्तोतुम् वा कथमकृतपुण्यप्रभवति पुण्य प्रभवति तनीयांसु पांसु ताचरणपङ्केभवम् विरिञ्चि सञ्चिन्वन् विरचयति लोकान विकलम् शौरिः कथमपि सहस्रेण शिरसा

दरिद्राणाम् चिन्तामनिगुणनिकाजन्म जनभो निमज्ञानाम् दंश्रुरस्य भवति त्वदन्यः पाणिभ्याम् अभयवरदो नैवतगणः स्वमेता नैवासी प्रकटितवराविच्य विनया मया त्रातुं दातुं फलमपि च माञ्छमधिकम् शरण्ये लोकाना तव हि चरणामेव निपुणौ हरि जननी पुरा नारी भूत्वा पुररिभुमभिक्षोभमनयत् स्मरो नत्वा रतिनयन लेहे नवपुषा मुनीन्तः प्रभवति हि मोहाय धनुर्पष्पं मौलीधता परीक्षीणा मध्ये परिणत शरश्चन्द्रवदना धनुर्बाणान् पाशम् शृणिमपि दधा दै रमधितुराषिका सुधा सिंहोर्मध्ये सुरविदपि वाटे परिवृते मणिद्वीपे दीपो विचिन्तामणिगृहे शिवाकारे मञ्चे परशिव पर्यङ्कनिनयाम् भजन् दित्वा धन्यः कतिचन चिदानन्दरी मही मूलाधारे कमपि मणिपुरे स्थितं स्वाधिष्ठाने हृदि मरुतमानाशरी